नमस्कार मित्राणि शुभसन्ध्या। काण्ट्राक्ट् हैस्कूल् टीचर् विंशति द्वाविंशति अथवा त्रयोविंशति निमित्तं ये सिद्धतां कुर्वन्ति तेषां कृते एव अद्यतनसत्रमस्ति। अत्र अद्य वयं परीक्षादृष्ट्या ये खलु उत्तमाः प्रश्नाः सन्ति, परीक्षोपयोगिनः प्रश्नाः सन्ति, तान् एव अत्र आलोचनां कुर्मः। पूर्वमपि परीक्षा नाम एतादृशानां प्रश्नानामपि वयं आलोचनां कृतवन्तः। तस्य लिङ्क् उपरि ऐ बटन् मध्ये उपलभ्यते। यदि एतावत्पर्यन्तं भवन्तः तद् न दृष्टवन्तः, उपरि ऐ बटन् मध्ये गत्वा द्रष्टुम् अर्हन्ति। सम्प्रति पश्यन्तु एव संस्कृतभाषाशिक्षणपद्धतिः पुनश्च संस्कृतभाषामनोविज्ञानसन्दर्भीय केचन परीक्षोपयोगिप्रश्नान् एव आलोचनां कुर्मः एव। ये गूगल् मीट् द्वारा पठितुं न शक्नुवन्ति ते इतः द्रष्टुम् अर्हन्ति। स्वकीयमित्रैः साकम् अपि एतत् शेर् कर्तुम् अर्हन्ति, येन सर्वे उपकृताः भवितुं शक्नुवन्ति एव। टेलिग्राम् मध्ये अवश्यं प्रविशन्तु, ततः भवन्तः प्रत्येकविषयस्य PDF आदिकमपि प्राप्स्यन्ते एव। लिङ्क् डिस्क्रिप्शन् मध्ये उपलभ्यते एव। अत्र प्रथमः प्रश्नः अस्ति, व्यापकं पठनं छात्राणां रुचिं वर्धयति। एतत् उक्ति कियत् सत्यम् अथवा कुत्र सम्मतिं दर्शयति? अपरिचितशब्दानाम् अर्थस्य अनुमानकरणे, पाठ आगतेषु व्याकरणविषयेषु, कवितासम्पाठे, आनन्दार्थं पाठस्य पठने। अत्र चत्वारः विकल्पाः सन्ति। व्यापकं पठनं छात्राणां रुचिं वर्धयति नाम शब्दं प्रश्नम् एकवारम् अवगच्छन्तु एव। व्यापकं पठनं यदा किं भवन्तः कुर्वन्ति, अधिकं पठनं कदा कुर्वन्ति? भवतः पठनं व्यापकं कदा भवति? व्यापक इति शब्दस्य अर्थम् अवगच्छन्तु एव। व्यापकम् इत्युक्ते अधिकं जनानां व्यापकसमागमः भवति, इत्युक्ते अधिकाधिकजनानाम् आगमनं भवति। तद्वदेव व्यापकपठनं छात्राणां रुचिं वर्धयति। कीदृशं तत् पठनं भवति? अपरिचितशब्दानाम् अर्थस्य अनुमानकरणे, यदि शब्दः अपरिचितः अस्ति, शब्दः परिचितः नास्ति, तस्य अर्थं ज्ञातुं वयम् अधिकं पठामः वा? सत्यं भवितुम् अर्हति एव। पाठे आगतेषु व्याकरणविषयेषु, एतदपि समीचीनं भवितुम् अर्हति। एवं नास्ति, यदि व्याकरणगतविषयः भवति, तादृशः केचन छात्राः भवन्ति येषां व्याकरणरुचिः अस्ति, ते तथैव पठन्ति एव। यदि पाठे व्याकरणगतविषयः अस्ति तर्हि तथैव पठन्ति एव। कवितासम्पाठे यदि कविता अधिकम् अस्ति तर्हि तदर्थमपि पठन्ति, येषां रुचिः कवितामध्ये अस्ति। आनन्दार्थं पाठस्य पठने, पाठस्य आनन्दप्राप्तिनिमित्तं यदि पठामः, तत्र प्रायः पश्यन्तु चत्वारः विकल्पः समानः एव अस्ति। अत्र समीचीनं विकल्पं किं भवितुम् अर्हति भवन्तः वक्तुं शक्नुवन्ति। यदि पश्यामः चेत् अत्र विकल्पद्वयं प्रायः शुद्धं भवति, प्रथमः पुनश्च चतुर्थः एव। तथापि अधिकाधिकं यदि स्पष्टम् आगच्छति चेत् प्रथमः विकल्पः एव अस्ति। पश्यन्तु, प्रत्येकं विकल्पम् एकवारम् अवगच्छन्तु किमर्थं प्रथमविकल्पः शुद्धमस्ति। अग्रे पश्यामः द्वितीय चतुर्थ तृतीय किमर्थम् अशुद्धं पश्यन्तु। व्यापकं व्याकरणगतविषयः अस्ति, तदर्थं छात्राः व्यापकं पठनं न कुर्वन्ति। व्यापकं पठनं किमर्थं कुर्वन्ति? यथा किमपि उपन्यासः अस्ति अथवा किमपि कथादिकम् अस्ति, यथा अभिज्ञानशाकुन्तलम् अस्ति। अभिज्ञानशाकुन्तलं भवन्तः किमर्थं पठन्ति? तस्य कारणम् एवम् अस्ति, यद् तस्य वारं वारं पठनं भवति। वयं तत्र केचन अपरिचिताः शब्दाः सन्ति, पुनश्च तद् पाठं पठित्वा वयम् आनन्दं प्राप्नुमः। तदर्थम् अस्माकं तं विषयं वारं वारं पठनं भवति। यथा स्वप्नवासवदत्तम् इति एकं नाटकम् अस्ति भाषस्य एव। तत् नाटकं किमर्थं भवन्तः वारं वारं पठन्ति? तस्य कारणमस्ति, तत्र तादृशाः केचन शब्दाः सन्ति यैः शब्दैः अस्माकं परिचयः नास्ति। अतः वक्तुं शक्नुमः व्याकरणविषयार्थं वयं न पठामः। साहित्यस्य पठनं व्याकरणनिमित्तं न भवति, अतः अशुद्धं भवति। कवितासम्पाठे कवितां पठितुमपि न भवति, अतः अयं विकल्पमपि न भवति। यदि पश्यामः चेत् अत्र विकल्पद्वयं शुद्धं भवति। अपरिचितशब्दानाम् अर्थस्य अनुमानकरणे व्यापकं किमर्थं पठामः, अथवा यदि पाठ्ययोजनम् एकवारं भवन्तः पश्यन्ति, तत्र किं भवति? आदर्शवाचनं भवति, तदनन्तरम् अनुवाचनं भवति, पुनश्च अशुद्धिसंशोधनं काठिन्यनिवारणम् अस्ति, अनन्तरं शिक्षकः विषयं बोधयति। तत्र किं भवति? वारं वारं पठनं किमर्थं भवति? आदर्शपाठनं शिक्षकस्य अभवत्, पुनश्च अनुपाठः अथवा अनुवाचनं किमर्थम् आवश्यकं भवति इत्युक्ते तस्य कारणं भवति। वारं वारं यदि छात्रः एकं विषयं पठति, तत्र यदि कश्चन शब्दः अपरिचितः अस्ति, तस्य अनुमानम् अथवा तस्य अर्थं ज्ञातुम् अर्हति। अतः सम्यक् विकल्पः प्रथमविकल्पः भवति। चतुर्थविकल्पः अपि भवति, किन्तु
यदि भवन्तः सीटेट् मध्ये एतत् प्रश्नं पश्यन्ति तत्र विकल्पत्वेन एव प्रथमः विकल्पः अस्ति, अतः सम्यक् विकल्पः तदेव भवितुम् अर्हति। सौन्दर्यनिमित्तं सौन्दर्यभावप्राप्तिनिमित्तम् आनन्दार्थं पाठस्य पठनं भवति एव। अग्रे गच्छामः द्वितीयं प्रश्नं प्रति। आगमनविधेः सोपानानि सन्ति। आगमनविधिः तु जानन्ति एव, अत्र व्याकरणपाठनाय आवश्यकं भवति आगमनविधिः। आगमनविधिः निगमनविधिः इति विधिद्वयं भवति। तस्यापि नामद्वयं भवति, आगमनविधिः पुनश्च निगमनविधिः, एतयोः नामद्वयं भवति। आगमनविधेः अन्यनाम अस्ति आरोहपद्धतिः इति, पुनश्च निगमनविधेः अन्यनाम अस्ति अवरोहपद्धतिः इति। अतः आगमनविधेः सोपानानि सन्ति, नाम अस्माकं चत्वारि सोपानानि भवन्ति एव, आरोहपद्धतिः भवतु अथवा अवरोहपद्धतिः भवतु, तद्वदेव आगमनविधिः निगमनविधिः मध्ये अपि समानं भवति एव। अत्र कानि सोपानानि सन्ति इति आगमनविधिः मध्ये पृच्छति। उदाहरण प्रस्तावना निरीक्षण नियमनिर्धारणः। उदाहरण प्रस्तावना नियमनिर्धारणं निरीक्षणं। परवर्ती समये अस्ति निरीक्षण नियमनिर्धारण उदाहरण प्रस्तावनं, नियमनिर्धारण निरीक्षण उदाहरणं प्रवचनं। समीचीनं विकल्पम् अत्र किं भवितुम् अर्हन्ति, भवन्तः वक्तुम् अर्हन्ति एव। आगमनविधेः सम्यक् विकल्पः किं भवति पश्यन्तु। अत्र उदाहरणं प्रस्तावना निरीक्षण नियमनिर्धारण, परवर्ती समये अस्ति द्वितीय तृतीय तृतीय चतुर्थ न भवितुम् अर्हति, यतो हि निरीक्षणं तु कदापि आगमनविधिः मध्ये प्रारम्भे न आगच्छति, निरीक्षणं कदापि प्रारम्भे कोऽपि न करोति। अनन्तरम् अस्ति नियमनिर्धारणं। नियमनिर्धारणं भवति एव अवरोहपद्धतिः मध्ये प्रारम्भिकसमये, अतः तृतीय चतुर्थ विकल्पः न भवति। भवति चेत् कः विकल्पः, प्रथम अथवा द्वितीय विकल्पः भवितुम् अर्हति। पश्यन्तु उदाहरण प्रस्तावना निरीक्षण नियमनिर्धारण, पश्यामः चेत् तत्र समीचीनं विकल्पः भवति प्रथम विकल्पः एव। उदाहरण सम्यक् विकल्पः द्वितीयप्रश्नस्य प्रथमः एव भवति, प्रारम्भिकसमये उदाहरणं ददाति, परवर्तिसमये प्रस्तावना निरीक्षण नियमनिर्धारणं भवति। इत्युक्ते उदाहरणरूपेण एकम् अपि शब्दं वदामि, यथा आगमनविधिः मध्ये कथं व्याकरणं पाठनीयं, प्रारम्भिकसमये स दर्शयति एव अद्य जुक्त अपि, अद्य जुक्त अपि, अनन्तरम् एतद् उदाहरणं भवति, अनन्तरं तत्र किं करोति, दर्शयति अद्यापि। एतत् किं भवति, प्रारम्भिकसमये उदाहरणं ददाति, प्रस्तावना करोति, निरीक्षणं करोति। अत्र निरीक्षणमध्ये किं दर्शयति, अद्य मध्ये अन्तिमे अवर्णः अस्ति, अपि मध्ये अ अस्ति, उभयोः मेलनेन किं भवति, आ इति भवति, एतदपि स दर्शयति। परवर्ती समये सः किं वदति, अ पुनश्च अ एतयोः मेलनेन आ इति वर्णस्य आगमनं भवति, एतदेव भवति स्वरसन्धि। अनन्तरं नियमं वदति दीर्घसन्धिविषये, एतत् दीर्घसन्धिः अंशः अस्ति, दीर्घसन्धिमध्ये अनन्तरम् अ इति वर्णस्य यदि आगमनं भवति तर्हि तत्र किं भवति, दीर्घसन्धिः भवति। तद्वदेव कविजुक्त इन्द्र कवीन्द्र, एकमेकम् उदाहरणं स्थापयति। अतः प्रारम्भिकसमये उदाहरणम्, अनन्तरं प्रस्तावना निरीक्षण नियमनिर्धारणं। नियमनिर्धारणम् इत्युक्ते सूत्रविषये वक्तव्यम्, अन्तिमे भवति, अतः अत्र समीचीनविकल्पः प्रथमः विकल्पः भवति एव। ये केपि अत्र पठितवन्तः ते एतत् सर्वं जानन्ति, इत्युक्ते BEd मध्ये एतत् सर्वं ये खलु अधीतवन्तः ते तेषां विषये प्रश्नानां विषये जानन्ति एव, सरलरूपेण अपि समाधायितुम् अर्हन्ति। परवर्ती प्रश्नः अस्ति, प्रश्नः यदि वयं पश्यामः चेत् साक्षात् एव सीटेट् तः अस्ति एव। शिक्षकः लेह इत्यस्य उपरि एकस्य पाठस्य आरम्भं करोति। लेह इत्युक्ते लद्दाख् इति भवन्तः अवगच्छन्ति एव। लेह लद्दाख् इति भवन्तः जानन्ति, अस्माकम् उत्तरभारते एव अस्ति। साम्प्रतिकसमये एतदेकं केन्द्रशासित अञ्चलरूपेण केन्द्रशासितप्रदेशरूपेण अपि वर्तते एव। पूर्वं जम्मूकाश्मीरेण सह योजितः आसीत्, किन्तु इदानीं लेह इति स्थानं स्वतन्त्रमस्ति। शिक्षकः लेह इत्यस्य उपरि एकस्य पाठस्य आरम्भं करोति। आरम्भात् पूर्वं स अधोनिर्दिष्टचित्रं कृष्णफलके लिखित्वा चर्चाम् आरभते। किं करोति शिक्षकः, प्रारम्भिकसमये एतादृशमेकं चित्रं निर्माणं करोति, चित्रस्य निर्माणं करोति, तत्र दर्शयति लेह इति मध्ये लिखति, एतत् द्रष्टुमर्हन्ति। अनन्तरं प्रसिद्धस्थानानि इति दर्शयति, पुनश्च लेह इत्यस्य वातावरणं दर्शयति, खाद्यसंस्कृतिः दर्शयति, भाषा लिखति। अनन्तरं प्रसिद्धस्थानानि लेह मध्ये कानि कानि प्रसिद्धस्थानानि सन्ति तद् वदति, पुनश्च वदति वातावरणं, तत्रस्य वातावरणं कीदृशमस्ति तद् वदति। परवर्ती समये खाद्य तत्र जनाः कीदृशं खाद्यं खादन्ति, भोजनं तेषां कीदृशमस्ति तद् वदन्ति, पुनश्च तत्रत्य भाषा कीदृशी अस्ति तस्मिन् विषये चर्चां करोति। अतः एतादृशी चित्रस्य नाम एवं कृत्वा सः आरम्भं करोति।
कृष्णफलके शिक्षकेन विरचितम् एतत् चित्रम् अस्ति। शिक्षकेन यत् चित्रं कृष्णफलके विरचितं तत् चित्रं किम् अस्ति? राज्यमानचित्रम् अस्ति वा? तद् राज्यमानचित्रं दृश्यते वा? नास्ति, अतः प्रथमविकल्पः शुद्धः भवति एव। संकल्पनात्मकं मानचित्र, कान्सेप्ट् मैप्, विषयकमानचित्र अथवा मानचित्रणयन्त्रं। समीचीनम् उत्तरम् अत्र किं भवितुम् अर्हति भवन्तः वक्तुं शक्नुवन्ति एव। कृष्णफलके शिक्षकेन विरचितं मानचित्रं कीदृशं मानचित्रम् अस्ति अथवा चित्रं कीदृशं चित्रम् अस्ति? तर्हि सम्यक् विकल्पं ये जानन्ति वक्तुम् अर्हन्ति एव। अत्र पश्यामः चेत् समीचीनं विकल्पं भवति। राज्यमानचित्रं तु न भवति एव, ते तावत् ज्ञातवन्तः एव। अतः सम्यक् विकल्पः संकल्पनात्मकमानचित्र इति। यदि वयं पश्यामः चेत् कति विधमानचित्राणि सन्ति इत्युक्ते अत्र वयं वक्तुं शक्नुमः मानचित्राणां 6 प्रकाराः सन्ति। इत्युक्ते प्रारम्भिकसमये किमस्ति? भौतिकमानचित्रम् एकं भवति एव, यत्र भौतिकस्थितिं दर्शयति। द्वितीयं भवति जलवायुसम्पर्कीयमानचित्रं। पुनश्च अस्ति स्थलाकृतिमानचित्र, इत्युक्ते स्थलांशानां विषये तत्र दर्शयति। पुनश्च तद्वदेव आर्थिकमानचित्रं, रोड मैप भवति, पुनश्च थोमेटिक मैप। एवं प्रकारेण मानचित्राणां 6 विध एव भवन्ति एव। परवर्ती प्रश्नं प्रति गच्छामः। व्याकरणपाठयोजनायां क्रमः वर्तते। व्याकरणपाठ्ययोजनामध्ये किं क्रमः अस्ति, सम्यक् क्रमः अस्ति इति प्रश्नं करोति एव। प्रस्तुतीकरणं, पुनश्च सामान्यीकरणं, नियमीकरणं, नियमीकरणं, सामान्यीकरणं, प्रस्तुतीकरणं, सामान्यीकरणं, नियमीकरणं, प्रस्तुतीकरणं, प्रस्तुतीकरणं, नियमीकरणं, सामान्यीकरणं। समीचीनम् उत्तरम् अत्र किं भवति भवन्तः वक्तुं शक्नुवन्ति एव। व्याकरणपाठ्ययोजनायाः कः उचितः क्रमः अस्ति इति प्रश्नं करोति एव। पश्यन्तु, अत्र पश्यामः चेत् नाम सम्यक् उत्तरं भवति प्रथमः विकल्पः एव। कथं पश्यन्तु, व्याकरणपाठ्ययोजनां यदा वयं चालयामः तत्र पद्धतिद्वयं चलति। एकमस्ति आरोहपद्धतिः, अन्यमेकमस्ति अवरोहपद्धतिः। अतः प्रस्तुति व्याकरणपाठ्ययोजना मध्ये आरोह भवति, अवरोहपद्धतिः भवति। आरोहपद्धतिः अत्यन्त आवश्यकानुकूला भवति एव। यदि अन्यपद्धति अपेक्षया किञ्चित् अस्माकं आरोहपद्धतिः छात्र उपयोगी एव भवति। तत्र किं प्रारम्भिकसमये किं कार्यं भवति? प्रस्तुतीकरणं, परवर्तिसमये भवति सामान्यीकरणं, पुनश्च नियमीकरणम्। एवं प्रकारेण नियमं चलति एव। सम्यक् अत्र उत्तरं भवान् उक्तवान् एव। प्रथमः विकल्पः एव प्रस्तुतीकरणं, सामान्यीकरणं, नियमीकरणम् इति। इत्युक्ते प्रारम्भिकसमये उदाहरणं वक्तव्यं, परवर्तिसमये तस्य उदाहरणस्य स्पष्टतां करणीयं। यथा पूर्वमेव अहम् उक्तवान्, अद्यजुक्त अपि, अद्यापि दीर्घसन्धिः इति भवति। प्रारम्भिकसमये अद्यजुक्त अपि इति वक्तव्यं, तदनन्तरमेव तत्र परिवर्तनीयम्, तत्र वक्तव्यम्, अत्र दीर्घसन्धिनियमः प्रचलति इति। परवर्ती प्रश्नः अस्ति, प्रभाविरूपेण बालाः लेखनस्य अधिगमं करिष्यन्ति यदा लेख्यं छात्रः शिक्षकात् अज्ञापनेन स्वीकुर्वन्ति, लेख्यं छात्राणां सन्दर्भानुकूलं सार्थकं च भवति, शिक्षकस्य सन्दर्भानुकूलं संस्कृतिपरकं च लेख्यं भवति, कथितध्वनिः लिखितरूपस्य सम्बन्धलेख्ये अस्ति। नाम प्रभाविरूपेण बालाः लेखनस्य अधिगमनं करिष्यन्ति। सामान्यरूपेण पश्यामः चेत् लेखनकौशलसम्पर्के अस्ति। लेखनकौशलस्य विकासः कदा करिष्यन्ति, छात्राणां लेखनकौशलस्य विकासः कदा भविष्यति इति प्रश्नं करोति एव। यदि छात्राः शिक्षकाणाम् आज्ञां यदि पालयन्ति, शिक्षकः यथा वदन्ति तथा यदि लिखन्ति, तेन छात्राणां लेखनकौशलस्य विकासः भवति वा न? तादृशलेखः श्रुतलेखः भविष्यति एव कदाचित्। परवर्ती विकल्पः अस्ति, लेख्यं छात्राणां सन्दर्भानुकूलं सार्थकं च भवेत्। छात्राः यद् लिखन्ति तद् छात्राणां विषयसम्पर्कीय भवेत्, पुनश्च सार्थकमपि भवेत् एव। सन्दर्भानुकूलं भवेत्, पुनश्च सार्थकं भवेत्। अयं विकल्पः कदाचित् भवितुम् अर्हति एव। शिक्षकस्य सन्दर्भानुकूलं संस्कृतिपरकं च लेख्यं भवेत्। एतदपि पश्यन्तु, अस्माकं कीदृशं लेखं भवति? श्रुतलेखवत् एव भवति। नाम शिक्षकस्य सन्दर्भानुकूलं, शिक्षकः यथा चिन्तयति तथैव लेखनीयं चेत् तेन कः लाभः अस्ति? अतः अयं विकल्पः न भवितुम् अर्हति। कथितध्वनिः लिखितरूपस्य सम्बन्धलेखे अस्ति। यद् वदति तदेव लिखति चेत् तस्य किं भवति? तदपि श्रुतलेखवत् एव भवति। यद् वदति तदेव लेखनकार्यं प्रचलति। अतः अयं विकल्पः न भवति एव। अतः सम्यक् विकल्पः अत्र भवति द्वितीयविकल्पः, लेख्यं छात्राणां सन्दर्भानुकूलं सार्थकं च भवति। यद् वयं लिखामः तद् लेखं किम् अस्ति? छात्राणां सन्दर्भानुकूलम्, इत्युक्ते छात्राणां यत् चिन्तयन्ति तदृश
तेन सह सम्बन्धितः भवेत् पुनश्च सार्थकं भवेत् एव। परवर्ती अस्ति कवितापाठयोजनायां न भवति पाठप्रबन्धनं काठिन्यनिवारणं साक्षात् अनुवादः सौन्दर्यानुभूतिप्रश्नाः। अत्र पश्यामः चेत् समीचीनविकल्पं भवति। काठिन्यनिवारणं तु आवश्यकं भवति एव। विना काठिन्यनिवारणं कथं वा वयं कवितां पाठयितुं शक्नुमः, विषयमेव पाठयितुं न शक्नुमः। सौन्दर्यानुभूतिः एतदपि आवश्यकं भवति, अतः अयं विकल्पः न भवति। अतः विकल्पद्वयमेव अवशिष्टं भवति, साक्षात् अनुवादः, अन्यं भवति पाठप्रबन्धनं। पाठप्रबन्धनम् इत्युक्ते विषयस्य प्रबन्धनं तु करणीयं भवति एव। यथा तत्र व्यवस्था करणीया भवति, के विषयाः पाठनीयाः, के विषयाः न पाठनीयाः, अद्य कियत्पर्यन्तं पाठयोजना एव अस्ति खलु। अतः प्रथमविकल्पः न भवति, यतो पाठप्रबन्धनमपि आवश्यकं भवति। साक्षात् अनुवादः कवितापाठयोजना मध्ये कदापि साक्षात् भवन्तः अनुवादं कर्तुं न शक्नुवन्ति एव। एकम् अहं सत्यं वदामि, एकं सुभाषितं तदेव आसीत्। भारतसम्वर्धे सन्दर्भे एव तस्य अनुवादं साक्षात् एव कृतवान् एव, किञ्चित् नाम विस्मरामि सुभाषितं, तथापि क्षणमेकं श्रापयामि। तत्र तथैव लिखितम् आसीत् यत् उत्तरं सागरं यस्य दक्षिणे, एतत् श्लोकं पश्यन्तु, एतस्य यदि साक्षात् अनुवादं कुर्वन्ति चेत् किं भवति? उत्तरं यद् समुद्रस्य हिमाद्रश्च दक्षिणं वर्षं तद् भारतं नाम भारती तत्र सन्तति। अहं विस्मृतवान् आसम् एतद् श्लोकं। पञ्चस्तरीतम इत्युक्ते पञ्चसप्ततितम स्वाधीनता अमृतमहोत्सवस्य अन्तिमदिवसे एव कश्चन एतत् स्थापितवान् आसीत् एव। उत्तरं यद् समुद्रस्य हिमाद्रश्च दक्षिणं वर्षं तद् भारतं नाम भारती तत्र यत्र सन्तति इति। इत्युक्ते अहम् एतस्य साक्षात् अनुवादं कृतवान्। इत्युक्ते उत्तरं यत् समुद्रस्य, अनन्तरं यः एतत् सुभाषितं स्थापितवान् आसीत् तस्मै अहं सूचितवान् अत्र अशुद्धमस्ति इति। उत्तरस्थाने दक्षिणं भवेत्, दक्षिणं यत् समुद्रस्य, पुनश्च हिमाद्रिश्चैव उत्तरम् इति। अनन्तरं प्रेषयति एव, साक्षात् पुस्तके यत् श्लोकम् अस्ति तदेव प्रेषयति। अनन्तरम् अहं चिन्तयामि एतत् कथं सम्यक् अस्ति इति। अनन्तरं यदा सम्पूर्णरूपेण पुस्तकं पश्यामि तत्र उल्लिखितं तथैव अस्ति। नाम कवितापाठक्षेत्रे तथा ज्ञातवान् एव, कवितापाठक्षेत्रे कदापि साक्षात् अनुवादः न करणीयः एव। अतः सम्यक् विकल्पः साक्षात् अनुवादः इति भवति एव। परवर्ती प्रश्नः अस्ति अधोलिखितेषु किं परिणाम उपागमस्य प्रतिफलं नास्ति? प्रोडक्ट् अप्रोच् इत्यस्य प्रतिफलं नास्ति इति प्रश्नं करोति। अधोलिखितेषु किं परिणाम उपागमस्य प्रतिफलं नास्ति? एतद् अत्यन्तं शिक्षाकेन्द्रितः अस्ति। एतत् व्यवहारवाद्य उपागम आधारितम् अस्ति। एतत् लक्ष्यम् अन्तिमप्रस्तुति उपरि अस्ति, अथवा एतस्य लक्ष्यं विचाराणाम् उत्पन्नो अस्ति। अत्र समीचीनविकल्पः किं भवितुम् अर्हति भवन्तः वक्तुं शक्नुवन्ति एव। अधोलिखितेषु परिणाम उपागमः प्रोडक्ट् अप्रोच् किं सम्यक् विकल्पः भवितुम् अर्हति भवन्तः वक्तुं शक्नुवन्ति एव। प्रोडक्ट् अप्रोच् किं भवितुम् अर्हति? अत्यन्तं शिक्षककेन्द्रितम् अस्ति वा, अथवा एतद् व्यवहार उद्योग आधारितम् अस्ति वा, अथवा एतद् लक्ष्यम् अन्तिमं प्रस्तुत्य उपरि अस्ति वा, अथवा एतस्य लक्ष्यं विचारणम् उत्पन्नो अस्ति। सम्यक् विकल्पः किं भवितुम् अर्हति भवन्तः वक्तुं शक्नुवन्ति एव। अत्र सम्यक् विकल्पः किं भवितुम् अर्हति पश्यामः चेत् अत्र समुचितविकल्पं भवति एतस्य लक्ष्यं विचारणम् उत्पन्नो इति अस्ति। अतः वक्तुं शक्नुमः एव अत्र सम्यक् विकल्पः। नाम परिणामस्य प्रतिफलं किं भवति? अत्यन्तं शिक्षाकेन्द्रितं भवति। यदि किमपि कार्यक्रमः अभवत्, एतस्य प्रश्नस्य अर्थम् अवगच्छन्तु एव। यदि किमपि कार्यक्रमः अभवत्, कार्यक्रमात् परं किं भवति? तत्र शिक्षककेन्द्रितं भवति। एतद् यथा शिक्षकः परीक्षां कृतवान्, इदानीं चिन्तयतु, अनन्तरम् आशानुरूपफलम् अथवा न फलं प्राप्तवान् अथवा न प्राप्तवान्, अतः परिणामः किमस्ति? शिक्षककेन्द्रितम् अस्ति। अवगच्छन्ति एव। यद् रिजल्ट् आगच्छति तेन शिक्षकः स्वस्य मूल्याङ्कनं कर्तुम् अर्हति, स्वस्य शिक्षणक्षेत्रे परिवर्तनम् आनेतुम् अर्हति। अतः एतत् प्रथमविकल्पः सम्यक् अस्ति एव। एतद् व्यवहारबाध्य उपागम आधारितम् अस्ति। बेस्ड् आफ् बिहेवियर् मोडेल् इत्युक्ते परीक्षावत् परीक्षामध्ये छात्रस्य परिणामं दृष्ट्वा अपि सः स्वस्य व्यवहारेषु अपि परिवर्तनम् आनेतुं शक्नोति एव। अतः एतदपि आवश्यकम् अस्ति एव। अन्तिमप्रस्तुति उपरि अस्ति एतत् लक्ष्यं स तद् दर्शयति। किं करोति नाम अनेन छात्रस्य यत्र यत्र समस्या भवति अथवा शिक्षकस्य यत्र यत्र समस्या भवति तेषां समस्यानां समाधानमपि भवितुम् अर्हति। अतः एतद् लक्ष्यम् अन्तिमप्रस्तुति उपरि अपि अस्ति। अतः अयं विकल्पः अपि सम्यक् भवति। किन्तु एतस्य लक्ष्यं विचारणम् उत्पन्न इत्युक्ते रिजल्ट् आगच्छति, अनन्तरं नूतनविचारः आगच्छति, एतत् सम्यक् न भवति एव।
विचारणमुत्पन्न प्रारम्भिकसमये आगच्छति एव। अतः सम्यक् अत्र विकल्पः भवति परिणामोपागमस्य प्रतिफलं कुत्र न भवति नाम विचारणम् उत्पन्न इत्यत्र न आगच्छति एव। अतः सम्यक् विकल्पः एव चतुर्थः अस्ति। परवर्ती प्रश्नं प्रति गच्छामः। असत्यं कथनं वर्तते श्रवणकौशल अभावे भाषणकौशलस्य विकासः नैव भवितुं शक्यते। श्रवणकौशलस्य अभावे भाषणकौशलस्य विकासः नैव भवितुं शक्यते। शुद्ध उच्चारणेन भाषणकौशलस्य विकासः करणीयं। वाचनेषु प्रथमम् आदर्शवाचनम् अस्ति, अन्तिमं च अनुवाचनम्। अनुवाचनम् अध्यापकनेतृत्वे भवति, अपि तु अनुकरणवाचनं छात्राणां नेतृत्वे भवति। यदि पश्यामः चेत् अयं प्रश्नः नाम CST 2022 मध्ये आसीत् एव। ये परीक्षायां लिखितवन्तः ते अत्र नाम वक्तुम् अर्हन्ति यद् एतत् प्रश्नः आसीत् अथवा नासीत् इति। असत्यकथनम् एतेषु किम् अस्ति इति भवन्तः अत्र वक्तुं शक्नुवन्ति एव। अत्र पश्यामः चेत् एकमेकं विकल्पं पश्यन्तु। श्रवणकौशलस्य अभावे भाषणकौशलस्य विकासः नैव भवितुं शक्यते। एतत् सत्यम् अस्ति एव। अत्र पश्यामः चेत् एतत् सत्यं भवति। यतोहि यदि पश्यन्तु यदि भवतः भाषणकौशलविकासं कर्तुम् इच्छन्ति तदर्थं श्रवणकौशलस्य विकासं करणीयमेव। यदि सः उत्तमरूपेण श्रोतुं न पारयति कदापि तस्य भाषणस्य अपि विकासः भवितुं न अर्हति। अतः प्रथमविकल्पं सत्यम् अस्ति एव। अतः अयं विकल्पः भवितुं न अर्हति एव। भाषणकौशलस्य अभावे क्षम्यतां श्रवणकौशलस्य अभावे भाषणकौशलस्य विकासं कदापि न भवितुम् अर्हति। शुद्ध उच्चारणं भाषणकौशलस्य विकासः करोति। यदि सम्यक् रूपेण सः यदि उच्चारणं करोति तेन अपि तस्य भाषणकौशलस्य विकासं भवति। एतदपि सम्यक् अस्ति एव। अतः अयं विकल्पः अपि न भविष्यति। परवर्ती अस्ति वाचनेषु प्रथमम् आदर्शवाचनम् अस्ति, अन्तिमं च अनुवाचनम् अस्ति। न, एतदेव अशुद्धम् अस्ति। पश्यन्तु, आदर्शवाचनं वाचनेषु प्रथमम् आदर्शवाचनम् एतत्तु सत्यमस्ति एव, किन्तु अन्तिमं यद् अनुवाचनम् अस्ति एतद् न भवति। अन्तिमं वाचनं किम् अस्ति? अन्तिमं वाचनं भवति मौनवाचनम् इति। अतः अयं विकल्पः एव कदाचित् सम्यक् भवति। परवर्ती विकल्पं पश्यन्तु। अनुवाचनम् अध्यापकनेतृत्वे भवति। यदा छात्राः अनुवाचनं कुर्वन्ति तस्मिन् समये तत्र नेतृत्वं स्वीकरोति अध्यापकः, सत्यं भवति एव। अपि तु किन्तु अनुकरणवाचनं छात्राणां नेतृत्वे भवति। अनुकरणवाचनं तत्र एकः छात्रः वदति अनन्तरम् अन्यछात्रः तस्य अनुकरणं कृत्वा वदन्ति। अतः सम्यक् विकल्पः अत्र भवति चतुर्थविकल्पः, असत्यं भवति एव। अतः अनुवाचनम् क्षम्यताम् एतत् सत्यं भवति एव। अनुवाचनम् अध्यापकनेतृत्वे भवति, अपि तु अनुकरणवाचनं छात्राणां नेतृत्वे। एतदपि सम्यक् भवति, किन्तु अत्र अशुद्धं भवति चेत् वाचनेषु प्रथमं वाचनम् आदर्शवाचनम् अस्ति, एतत् सत्यं भवति, किन्तु अन्तिमं वाचनं मौनवाचनम् अस्ति। अतः अत्र समीचीनविकल्पः भवति एव तृतीयविकल्पः एव। क्षम्यतां क्षणम् एकम्, अन्तिमं विकल्पं भवति तृतीयविकल्पः। अहं चतुर्थ इति उक्तवान् एव। परवर्ती प्रश्नं प्रति गच्छामः। प्रक्रिया उपागमानुसारं निम्नलिखितेषु कस्य उपयोगः लेखनकार्यस्य आरम्भकाले शिक्षकेण न क्रियते? प्रक्रिया उपागमानुसारं निम्नलिखितेषु कस्य उपयोगः लेखनकार्यस्य आरम्भकाले शिक्षकेण न क्रियते? विचाराणां मन्थनं, टिप्पणीलेखनं, प्रारूपलेखनं, संशोधनं। प्रक्रिया उपागम इत्युक्ते प्रोसेस् अप्रोच् नाम लेखनकार्यस्य आरम्भसमये कस्य आवश्यकता न भवति इति अत्र प्रश्नं करोति एव। सामान्यरूपेण यदि पश्यन्ति चेत् लेखनसमये सम्यक् रूपेण लेखनसमये कस्य लेखस्य आवश्यकता शिक्षकः न क्रियते। विचारणं मन्थनं, छात्रः किं चिन्तयति तस्य यदि विचारं तस्य किम् अस्ति एतस्मिन् विषये यदि सः चिन्तनं न करोति तेन भवितुम् अर्हति वा? प्रारम्भिकसमये विचारणं मन्थनस्य आवश्यकता भवति एव। भवन्तः किं किं लेखितुम् इच्छन्ति तत्तु चिन्तनीयम्। अतः प्रथमविकल्पः सम्यक् अस्ति। अत्र शिक्षकेण न क्रियते इति वदति। टिप्पणीलेखनम् अतः प्रारम्भिकसमये अतः टिप्पणी कदा दातव्यम् इत्युक्ते अन्तिमे दातव्यम्। अतः अवगच्छन्ति एव, आरम्भकाले टिप्पणी न दातव्यं। कथं लिखति तस्य इतोपि कुत्र कुत्र संशोधनं करणीयम् इत्यादि विषये कदा वक्तव्यम् इत्युक्ते अन्तिमे वक्तव्यम्। अतः आरम्भे एतत् कार्यं न प्रचलति एव। परवर्ती विकल्पः अस्ति प्रारूपलेखनम् इत्युक्ते सः किं किं लेखितुम् इच्छति, कस्मिन् विषये लेखितुम् इच्छति। अतः एतत् किं भवति? चिन्तनं करणीयं भवति। सः इत्युक्ते वर्षा ऋतुविषये लेखितुम् इच्छति, सः उपक्रमं लिखिष्यति, उपक्रमात् परं वर्षा ऋतुः कदा भवति इत्यादि विषये लिखिष्यति। अतः प्रारूपं लेखनीयं,
प्रारम्भिककार्यमस्ति, परवर्तिसमये संशोधनं भवति, एतदपि आवश्यकं कार्यं भवति। किन्तु टिप्पणी दत्ता प्रदानम् अथवा तस्मिन् विषये टिप्पणीलेखनम् एतत् प्रारम्भिकसमये आवश्यकं न भवति एव। अतः वक्तुं शक्नुमः अत्र वयं यद् सम्यक् विकल्पः टिप्पणीलेखनम् इति अस्ति इति। प्रथम तृतीय चतुर्थविकल्पं शुद्धम् अस्ति, टिप्पणी अन्तिमे एव दातव्यं। परवर्ती प्रश्न 10मः प्रश्नं प्रति गच्छामः। सत्यं कथनं वर्तते? प्राथमिककालात् प्राथमिकलक्षित अधिगमविशेषः भाषणं, प्राथमिकलक्षित भवति अधिगमविशेषभाषणम्, अथवा अन्तिमं कौशलं भवति मननं, लेखनकौशलस्य विकासे जैक्टाट् विधि, मौनवाचनम् अस्ति सस्वरवाचनं। सत्यं कथनं किम् अस्ति? प्राथमिकलक्षित अधिगमविशेष भाषणम् इति अस्ति, एतद् अशुद्धं भवति। प्रारम्भिकसमये अस्माकं प्रथमं कौशलं भवति श्रवणम्, अतः अयं विकल्पः अशुद्धम् अस्ति। अन्तिमं कौशलं मननम्, एतदपि अशुद्धम् अस्ति। अन्तिमं कौशलम् अस्माकं भवति लेखनम् इति, अतः अयं विकल्पः अपि अशुद्धम् अस्ति। अन्तिमं पश्यन्तु, मौनवाचनम् अस्ति सस्वरवाचनं। यदि मुखं नाम पिधानं कृत्वा यदा वदन्ति तदा स्वरं कुतः आगच्छति, अतः एतदपि अशुद्धम् अस्ति। सम्यक् उत्तरं भवति लेखनकौशलस्य विकासे जैक्टाट् विधि वदति, जैक्टाट् विधि प्रचलति इति। अतः सम्यक् उत्तरम् अत्र भवति तृतीयविकल्पः, लेखनकौशलस्य विकासे जैक्टाट् विधि इति। परवर्ती समय अस्ति, परवर्ती प्रश्नः अस्ति, पात्र अभिनय प्रत्येकं कक्षया अभिन्न अङ्गरूपेण स्यात्, यतः पात्रता अभिनयः इत्युक्ते रोल् प्ले प्रत्येकं भाषाकक्षे अभिन्न अङ्गरूपेण भवेत्। मुक्तरूपेण छात्राः गल्पकरणे समर्थाः भविष्यन्ति, एतत् कक्षा प्रबन्धने प्रभाविसाधनमस्ति, अथवा एतद् छात्राः कथा कण्ठस्थीकृत्वा समर्थाः भवन्ति, एतेन छात्राः सार्थकभाषा अभिव्यक्तुं समर्थाः भवन्ति। सम्यक् उत्तरम् अत्र किं भवितुमर्हति वक्तुं शक्नुवन्ति एव, नाम पात्र अभिनय इत्युक्ते रोल् प्ले अनेन भाषाकक्षया अभिन्नाङ्गरूपेण किमर्थं भवति? अत्र पश्यामः चेत् समीचीनविकल्पः भवति, एतेन छात्राः सार्थकभाषा अभिव्यक्तुं समर्थाः भवन्ति, स्वस्य भाषां स्वयम् अभिव्यक्तिं कर्तुम् एव समर्थाः भवन्ति, अतः सम्यक् विकल्पः अत्र भवति चतुर्थविकल्पः एव। परवर्ती प्रश्नः, ज्ञानस्य दृढीकरणाय प्रश्नाः भवन्ति, ज्ञानं दृढीकरणकर्तुं कीदृशाः प्रश्नाः भवन्ति? प्रस्तावनप्रश्नः, अन्वेषणप्रधानप्रश्नः, श्यामपट्टप्रश्नः, प्रवाहकौशलप्रश्नः। समीचीनं विकल्पं किं भवति वक्तुम् अर्हन्ति एव। ज्ञानस्य दृढीकरणनिमित्तं कीदृशाः प्रश्नाः अस्माकं प्रष्टव्याः एव? प्रस्तावनप्रश्नः, अन्वेषणप्रधानप्रश्नः, श्यामपट्टप्रश्नः अथवा प्रवाहकौशलप्रश्नः। समीचीनम् उत्तरम् अत्र भवति, अत्र समीचीनविकल्पः भवति एव अन्वेषणप्रधानप्रश्नः इति। अन्वेषणनिमित्तं ये प्रश्नाः भवन्ति, यथा ज्ञानस्य दृढीकरणं, ज्ञानं पुस्तके अस्ति, अतः तत्र पुस्तकात् अन्वेषणं कृत्वा एव नाम उत्तमप्रश्नाः भवतु अथवा तादृशानि उत्तराणि अपि छात्राः अन्वेषणं कुर्वन्ति, अतः सम्यक् विकल्पः अत्र भवति अन्वेषणप्रधानप्रश्नः। इति प्रस्तावनप्रश्नः प्रारम्भिकसमये भवति, श्यामपट्टप्रश्नः एतत् कक्षामध्ये प्रचलति एव, प्रवाहकौशलप्रश्नः शीघ्रम् अत्र पृच्छति, ये प्रश्नाः मुखस्थाः भवन्ति, अतः एते त्रयः न भवन्ति एव। ज्ञानस्य दृढीकरणनिमित्तं कीदृशः प्रश्नः भवेत् एव? अन्वेषणप्रधानः। छात्रः यस्य प्रश्नस्य स्वयम् अन्वेषणं करिष्यन्ति, तस्य उत्तरं यत्र अन्वेषणं करिष्यन्ति, तादृशः प्रश्नः आवश्यकी भवति एव। परवर्ती प्रश्नं प्रति गच्छामः। प्रदत्तविषयानुकृत्यं छात्राय एकां यदा लघुकवितां रचयितुं निर्दिशति, तदा सः एकं विषयं प्रदानं कृत्वा वयं छात्राणां कृते एकं लघुकवितां रचनां कर्तुम् एव वदामः, तदा सः किं करोति? सृजनात्मकचिन्तनं करोति, समान अनुभूतिकचिन्तनं करोति, समानरूपेण अनुभूतियुक्तचिन्तनं करोति, अथवा सहानुभूतिकचिन्तनं करोति, अथवा सांस्कृतिकचिन्तनं करोति। समीचीनं विकल्पं किं भवितुम् अर्हति वक्तुम् अर्हन्ति एव। एकं विषयं दद्मः, एकं विषयम् इदानीम् अस्ति इति चिन्तयन्तु, वर्षा ऋतुः इति। वर्षा इति एकं वयं तेषां कृते विषयं दत्तवन्तः एव। अनन्तरं छात्राणां कृते वयं वदामः एकं लघुकवितां रचनां करोतु। तत्र तेषां कीदृशस्य कौशलस्य विकासं भवति इत्युक्ते रचनात्मक सर्जनात्मक क्रियेटिव् थिङ्किङ्ग्। छात्रः वर्षां दृष्ट्वा किं चिन्तयति, वर्षा ऋतुविषये तस्य चिन्तनं किम् अस्ति, एतत् सर्वमेव तत्र रचनां भवति। अतः सर्जनात्मकचिन्तनम् इत्युक्ते क्रियेटिव् थिङ्किङ्ग् इत्यस्यैव नाम विकासः भवति एव। परवर्ती प्रश्नं प्रति गच्छामः। उद्देश्यकथनं घटकं वर्तते। प्रस्तावनप्रश्नानां, श्यामपट्टप्रश्नानाम्, अन्वेषणप्रधानप्रश्नानां, प्रवाहकौशलप्रश्नानाम्। उद्देश्यकथनम्, अत्र कथनम् इति अवदत् भ्रमवशात् एव। उद्देश्यकथनं कस्य एकं घटकम् इत्युक्ते अंशः अस्ति,
अत्र पश्यामः चेत् समुचितविकल्पः अत्र किं भवति, अत्र समुचितविकल्पः भवति प्रथमविकल्पः एव प्रस्तावना। विषयस्य विषयपाठनस्य किम् अस्माकम् उद्देश्यम् अस्ति तत् कदा वदामः वयं प्रस्तावनाप्रश्नमध्ये वदामः। अतः प्रस्तावनाप्रश्नस्य अनन्तरं कदाचित् वयं वदामः, अतः सम्यक् विकल्पः अत्र भवति प्रस्तावनाप्रश्नः इति। अन्यविकल्पान् पश्यन्तु, श्यामपट्टप्रश्नः, तत्र विषयसम्बन्धीयप्रश्नाः सन्ति, अतः उद्देश्यकथनं तत्र न आगच्छति। अन्वेषणं तत्र करोति छात्रः, अतः अन्वेषणप्रधानप्रश्ने अपि न आगच्छति। प्रभाकौशल अत्रापि न भवति, अतः उद्देश्यकथनं कुत्र भवति, प्रस्तावनाकौशले एव। परवर्ती प्रश्नः अस्ति, छात्रान् उत्कृष्टपाठकान् कर्तुं शब्दकोशीयविकासः महत्त्वपूर्णं घटकम् अस्ति। तदर्थम् अधोलिखितेषु किं प्रभावकारी पद्धतिः अस्ति। छात्र उत्कृष्टपाठकाः भवन्तु, तदर्थं वयं शब्दकोशीयविकासम् इत्युक्ते तस्य डिक्षनरी पवर् वयं वर्धयामः। तदर्थम् अधोलिखितेषु किं समीचीनम् अस्ति, डिक्षनरी पवर् विषये अत्र वदति एव। समानार्थी विपरीतार्थकानां च शब्दानां विस्तृतं शब्दराशिं छात्राः कण्ठस्थीकुर्याः। विपरीतशब्द पुनश्च समानार्थीशब्द, एतयोः कण्ठस्थीकरणम् आवश्यकं वा, नास्ति। कण्ठस्थीकरणं कदापि एकः अंशः न भवति एव शिक्षाक्षेत्रे। यदा यदा छात्राः नवीनशब्दं पश्यन्ति तदा ते शब्दकोशे अवलोकनं कुर्वन्ति। वारं वारं शब्दकोशस्य अवलोकनम् अपि न आवश्यकम् अस्ति एव। छात्राः पाठे कठिनशब्दान् रेखाङ्कितं कुर्युः, तेषां वाक्योपयोगं कुर्युः, एतत् सम्यक् भवति एव। नवशब्दस्य अर्थानुमानं कर्तुं छात्राः सन्दर्भस्य उपयोगं कर्तुं प्रयासं, सन्दर्भः इत्युक्ते पुस्तकस्य भवतु अथवा अन्येषां भवतु एव, पुस्तकं कवितम् इत्यादीनां सहायतां नयति। अतः सम्यक् विकल्पः पश्यामः चेत् चतुर्थः अपि न भवति, सम्यक् विकल्पः भवति तृतीयः एव। पश्यन्तु, शब्दकोशस्य विकासार्थं कदापि भवन्तः रटनं कार्यं न कुर्वन्तु। विपरीतशब्दान् वदतु, समानार्थशब्दान् वदतु, किन्तु तस्य कण्ठस्थीकरणम् अशुद्धं भवति एव। अतः प्रथमविकल्पम् अशुद्धः, द्वितीयविकल्पः वारं वारं शब्दकोशस्य सहायता, एतदपि अशुद्धम्। अतः तृतीयं शुद्धं किम् अस्ति, छात्राः पाठे कठिनशब्दान् रेखाङ्कितं कुर्युः, तेषां वाक्ये च उपयोगं कुर्युः। अनेन छात्राणां शब्दकोशस्य विकासः भवति एव। वेदानामुखत्वेन स्वीक्रियते व्याकरणं छन्द अनुवादयज्ञः। पश्यामः चेत् तत्र समुचितविकल्पः भवति एव। अस्माकं वेदाङ्गपुरुषस्य मुखं भवति एव व्याकरणम् इति। परवर्ती प्रश्नं प्रति गच्छामः। बालस्य जीवनस्य विषये महत्त्वपूर्णघटनानां विषये शिक्षकः अवलोकनं करोति, तेषाम् उपरि वर्णनात्मकम् अभिलेखं च करोति, किं तत् कथ्यते। बालकस्य जीवनं स पश्यति, जीवनस्य महत्त्वपूर्णघटान् सः अंशान् सः स्वीकरोति, अनन्तरं तेषाम् उपरि वर्णनात्मक इत्युक्ते एकं क्यारेक्टर् यथा अस्ति तद्वत् एकं किं करोति, अभिलेखं लिखति। अतः एतत् किम् उच्यते इति प्रश्नं करोति। अनुष्ठानशास्त्रं, सञ्चयिनी इत्युक्ते पोर्ट्फोलियो, अथवा अवलोकनम्, अथवा उपख्यानात्मक अभिलेखनम् इत्युक्ते किम् अत्र सम्यक् उत्तरं भवितुमर्हति, भवन्तः वक्तुं शक्नुवन्ति एव। एकं चिन्तयन्तु, यथा महापुरुषाणां जीवनी अस्ति, तद्वदेव एकः छात्रः किं करोति, एकस्य छात्रस्य जीवनीम् एकः शिक्षकः पश्यति, अनन्तरं तस्य जीवनी अनुगुणं सः एकं कथां लिखति। यथा भवन्तः तारे जमीन् पर इति चलच्चित्रम् अस्ति, तत्र एकस्य छात्रस्य जीवनी आधारितम् अस्ति एव। अतः सम्यक् विकल्पः यदि अत्र पश्यामः, अत्र भवति अन्तिमविकल्पः एव। सम्यक् विकल्पः किम् अस्ति, अन्तिमविकल्पः उपख्यानात्मक अभिलेखनम् इति। परवर्ती प्रश्नः अस्ति, दृश्यसाधनेषु परम्परागतसाधनं वर्तते। अस्माकं ये खलु दृश्यसाधनानि सन्ति, तेषु दृश्यसाधनेषु परम्परागतसाधनं किम् अस्ति। प्राचीनकाले आसीत्, इदानीमपि अस्ति। तादृशं साधनं किम् अस्ति, श्यामपट्टः, अनन्तशीर्षकखेपिका, अथवा आकृतिविस्तारकं सहरणकर्मः। अत्र पश्यामः चेत् सम्यक् विकल्पः अत्र भवति एव श्यामपट्टः इति। श्यामपट्टः एव अस्माकं सर्वप्राचीनपरम्परागतः एव अस्ति, प्राचीनकाले अपि आसीत्, इदानीमपि अस्ति। अतः सम्यक् विकल्पः अस्ति अत्र प्रथमविकल्पः एव। अनन्तशीर्षकखेपिका भवतु, आकृतिविस्तारकं भवतु, सहायककर्म, एतत् सर्वमेव नास्ति, इदानीम् आधुनिकतमयन्त्राणि सन्ति एव। परवर्ती प्रश्नः अस्ति, अधोलिखितेषु किं सफलसम्भाषणगतिविधिलक्षणं स्यात्। सफलसम्भाषणगतिविधिः इति कथा वक्तुं वयं पारयामः एव। कश्चन छात्रः सफलसम्भाषणं करोति, सम्यक् रूपेण सम्भाषणं करोति इति कदा वयं वक्तुं पारयामः। बालानां सहभागिविषमता, क्षमता भवति चेत् सम्यक् भवति, विषमता भवति चेत् नाम साधु न भवति। सफलसम्भाषणं कदा सः सफलसम्भाषणं गतिविधिः इति वक्तुं शक्नुमः। यदि ते वार्तालापक्षेत्रे यदि सम्यक् रूपेण ध्यानं प्रयच्छन्ति तदा भवति। बालानां सहभागिविषमता शुद्धं भवति एव। परवर्ती अस्ति,
सः गतिविधि येन बालानां कृते वार्तालापं कर्तुम् अवसरः लभ्यते। सः गतिविधि येन बालानां कृते वार्तालापं कर्तुम् अवसरः लभ्यते। एकं गतिविधिं व्यवस्थां कुर्मः येन छात्रः अधिकाधिकं वार्तालापं कर्तुं शक्नुवन्ति, येन तस्य सम्भाषणस्य विकासः कदा भवति? यदि सः अधिकं वार्तालापं करोति चेत् सः अधिकं तस्य सम्भाषणकौशलस्य विकासं भवितुम् अर्हति। केवलं लक्ष्यभाषायां वार्तालापं कर्तुं छात्रेभ्यः अवसरं दद्मः। यदि अस्माकं एकं लक्ष्यं भाषा भवतु, केवलं छात्रः संस्कृतेनैव वार्तालापं करिष्यन्ति, तद् लक्ष्यम् आधारीकृत्य केवलं वयं संस्कृतेनैव भाषणाय अवसरं दद्मः, तेन छात्राणां भाषणस्य विकासः भवति वा? न। कक्षायाः प्रबन्धने प्रभावं स्थापयितुं ध्यानाकर्षणशीलछात्रेभ्यः अधिकं वार्तालापं कर्तुम् अनुमतिः दीयते। ये उत्तमाः छात्राः सन्ति तेषां कृते केवलं दद्मः वा अवसरम्, एतदपि अशुद्धं भवति। अतः सम्यक् विकल्पः अत्र यदि पश्यामः चेत् अत्र सम्यक् विकल्पः भवति द्वितीयविकल्पः। सः गतिविधिः येन बालानां कृते वार्तालापं कर्तुम् अवसरः लभ्यते, येन छात्राणां विकासः भवति, वार्तालापं कर्तुं ते अधिकं समयं प्राप्नुवन्ति, सः एव सम्भाषणकौशलस्य विकासं कर्तुम् अर्हति एव। परवर्ती एव प्रश्नं प्रति गच्छामः। 20 प्रश्नः अस्ति, पाठ्यपुस्तकं नास्ति इत्युक्ते पाठ्यपुस्तकस्य आवश्यकता कस्मिन् क्षेत्रे न भवति इति प्रश्नं करोति। गृहकार्य सुविधाजननं पाठ्यपुस्तकेन गृहकार्यं सुविधा तु भवति एव, अतः प्रथमविकल्पः शुद्धं भवति एव। परवर्ती प्रश्नं प्रति, स्मरणे सहायकं यदि विषयं स्मरणं कर्तुम् इच्छन्ति तदर्थमपि पुस्तकस्य आवश्यकं भवति, अतः अयं विकल्पमेव शुद्धम् अस्ति। भाषाशिक्षणे साध्यं भाषा पाठनार्थम् इत्युक्ते भाषां यदि भवन्तः पाठयितुम् इच्छन्ति तदर्थं पाठ्यपुस्तकस्य आवश्यकता न भवति एव। यथा भवन्तः स्पोकन् इङ्ग्लिश् कोर्स् पश्यतु अथवा संस्कृतभारतद्वारा प्रचलितः सम्भाषणवर्गं पश्यन्तु, तत्र भाषाशिक्षणं भवति, भाषाशिक्षादानं भवति, तत्र पाठ्यपुस्तकस्य आवश्यकता न भवति एव। अतः सम्यक् विकल्पः अत्र भवति ऑप्शन सी एव। शिक्षण अवलम्बनार्थमपि पुस्तकस्य आवश्यकता भवति, अतः सम्यक् विकल्पः अत्र अस्ति भाषाशिक्षणं साध्यं, भाषाशिक्षणार्थम् आवश्यकं न भवति। बायोगोस्की महोदयानुसारं डेस् भाषया अधिगमार्थं सर्वत्र महत्वपूर्ण घटकं। बायोगोस्की महोदयस्य मतं भवति सामाजिक भावविनिमय इत्युक्ते सोशियल् इंटरेक्शन् भवति एव, अतः सम्यक् विकल्पः अत्र अस्ति सोशियलैजेशन्। बायोगोस्की महोदयस्य मतं भवति सामाजिक भावविनिमयः इति, अतः सम्यक् विकल्पः अत्र भवति प्रथम विकल्पः एव। पाठ्यपुस्तकं, वेतार्यन्त्रं, शब्दकोश एते उपकरणानि सन्ति एव, एतानि आवश्यकानि न भवन्ति। बायोगोस्की महोदयस्य मतानुसारं किं भवति, भाषा अधिगमार्थं सामाजिक भावविनिमयः नित्यान्तम् आवश्यकं भवति एव। परवर्ती प्रश्नं प्रति गच्छामः। मूल्याङ्कनं वर्तते व्यापकं निरीक्षणं, सततं निरीक्षणं, परीक्षणेन सह परिष्करणं, सर्वेपि विकल्पः। मूल्याङ्कनम् एकं कीदृशम् अस्ति? एकं व्यापकं निरीक्षणम् अस्ति, सत्यमस्ति, तत्र संशयः न भवेत् एव। सततं निरीक्षणं, वारं वारम् निरीक्षणं भवति, एतदपि सम्यक् भवति। परीक्षणेन सह परिष्करणं भवति, प्रारम्भिकं केवलं परीक्षणं करोति इति न मूल्याङ्कनं, तेन सह परिष्करणं, यत्र यत्र अशुद्धताम् अस्ति तत्रापि संशोधनमपि करोति, अतः अयं विकल्पः अपि शुद्धं भवति एव। अतः यदि पश्यामः चेत् तत्र समुचितविकल्पं भवति सर्वे विकल्पाः इति, ऑप्शन डी एव अत्र सम्यक् विकल्पः एव अस्ति, अतः सम्यक् विकल्पः किम् अस्ति, ऑप्शन डी सर्वे अपि विकल्पाः इति। परवर्ती प्रश्नं प्रति गच्छामः। परवर्ती प्रश्नः भवति 23 प्रश्नः, सम्भाषणकौशलस्य अभ्यासार्थम् अधोलिखितेषु किं सर्वाधिकम् उपकारकं भवति? सम्भाषणकौशलस्य विकासनिमित्तम् अधोलिखितेषु किं सर्वाधिकम् उपकारकम् अस्ति? कस्यचित् विषयस्य उपरि छात्रे एका लघ्वी औपचारिकप्रस्तुतिः करणीया, अत्र सम्भाषणकौशलस्य विकासः अस्ति, अतः औपचारिकरूपेण प्रस्तुतं करोति, कदाचित् भवितुम् अर्हति एव। परवर्ती विकल्पं पश्यन्तु, शिक्षकः छात्रेभ्यः एकम् उद्देश्यमूलकं श्रुतं लेखनं दद्यात्। श्रुतलेखनेन किं सम्भाषणकौशलस्य विकासं भवितुम् अर्हति वा? न, अतः अयं विकल्पः शुद्धम् अस्ति एव। प्रदत्तानां सङ्केतानाम् आधारेण छात्राः कथयाः स्वबुद्ध्या स्वशब्दैः उपस्थापनं कुर्युः। एकं विषयं तत्र प्रदानं भविष्यति, तत्र छात्राः किं करिष्यन्ति, स्वबुद्धिद्वारा स्वशब्दैः एव उपस्थापनं करिष्यन्ति, अयं विकल्पः अपि कदाचित् भवितुम् अर्हति, सम्यक् एव। परवर्ती अस्ति पश्यन्तु, छात्रे एकस्याः परियोजनाय उत्तमम् अभिलेखस्य प्रस्तुतिकार्यः, अतः चतुर्थविकल्पः भवति छात्र स्वानुगुणं स्वस्य चिन्तनानुगुणम् एकं कथम् अथवा एकम् अभिलेखं प्रस्तुतं कुर्वन्ति, किं सम्यक् भवितुम् अर्हति, भवन्तः वक्तुम् अर्हन्ति एव। अत्र पश्यामः चेत् सम्यक् विकल्पः भवति एव, तृतीयविकल्पः एव। किं भवति पश्यन्तु, तृतीयविकल्पे किम् उल्लिखितः अस्ति, तृतीयविकल्पे वदति सः छात्राः अत्र किं कुर्वन्ति, प्रदत्तानां सङ्केतानाम् आधारेण, तत्र सङ्केतः भवति। प्रश्नम् एकवारम् अवगच्छन्तु, सम्भाषणकौशलस्य अभ्यासनिमित्तम् अर्थात् विकासनिमित्तं तत्र शिक्षकः किं करोति, एकं बिन्दुं ददाति, एकं सङ्केतः इत्युक्ते
त्रिचत्वारि बिन्दु ददाति बिन्दु आधारेण छात्राः किं कुर्वन्ति स्वबुद्धिद्वारा स्वशब्द एव कथं यदा उपस्थापनं कुर्वन्ति तेन नाम किं भवति सम्भाषणस्य अभ्यासः भवति एव। परवर्ती अस्ति शिक्षण अधिगम साधनं प्रयोगम् उद्देश्यं नास्ति। शिक्षण अधिगम साधनानां प्रयोगम् उद्देश्यं नास्ति। रुचिवर्धनं ज्ञानस्य परिपृष्ठता सक्रियता ज्ञानस्य अस्थायीकरणं। सम्यक् विकल्पः किं भवितुमर्हति अत्र भवन्तः वक्तुं शक्नुवन्ति एव किं भवितुमर्हति रुचिवर्धनम् अथवा ज्ञानस्य परिपृष्ठता अथवा सक्रियता अथवा ज्ञानस्य अस्थायीकरणं। सम्यक् विकल्पः किं भवितुमर्हति भवन्तः वक्तुं शक्नुवन्ति एव अत्र किं समीचीनं विकल्पं भवितुमर्हति। रुचिवर्धनं तु शिक्षण अधिगम साधनं प्रयोग उद्देश्यं भवति एव किन्तु सम्यक् विकल्पं यदि पश्यामः चेत् तत्र समुचितविकल्पं भवति चतुर्थविकल्पे एव ज्ञानस्य अस्थायीकरणमेव अधिगमस्य एकं साधनं न भवति एव ज्ञानस्य स्थायीकरणमेव अस्माकं लक्ष्यं भवति एव अतः समुचितविकल्पः अत्र ऑप्शन डी एव भवति एव ज्ञानस्य परिपृष्ठता भवेत् सक्रिय छात्रः भवेत् रुचित शिक्षणं भवतु एतत् सर्वम् अस्माकं लक्ष्यं भवति किन्तु ज्ञानस्य अस्थायीकरणम् अस्माकं लक्ष्यं न भवति। परवर्ती प्रश्नः अस्ति पठनस्य का अवस्था छात्राणां ज्ञानेन सह नवीन अधिगृहीतस्य ज्ञानस्य तथा च कक्षयः बहिर्जगत्सम्बन्धं स्थापने सहायतां करोति। पठनस्य का अवस्था कीदृशं पठनं किञ्चित् नूतनज्ञानं प्रदानं करोति पुनश्च बहिर्जगतेन सह अपि संसारशाकमपि सम्बन्धं स्थापयितुम् अर्हति। पूर्वपठनं मध्यपठनं पठनात् पूर्वं परे पठनं पारे पठनम् इति परे पठनम् इति भवति। एकमेकं बिन्दुम् अवगच्छन्तु एव। प्रारम्भिकसमये अस्ति पूर्वपठनं पाठनात् पूर्वं यदि सः शिक्षकस्य पाठनात् पूर्वं यदि छात्रः तमेव विषयं यदि पठति तेन किं भवति सः विषयम् अवगन्तुम् अर्हति अतः अयं विकल्पः अशुद्धमेव। मध्यपठनं यदि शिक्षकस्य पठनसमये यदि छात्रः समानविषयं यदि पठति तेन किं भवति अस्माकं विषयस्य दृढीकरणं भवति न तु तेन ज्ञानस्य वर्धनं भवति। पठनात् पूर्वम् इत्युक्ते समानः अस्ति पूर्वपठनं यदस्ति तदेव अस्ति पठनात् पूर्वम् इति अतः अयं विकल्पः न भवति। वयं विषयं पूर्वं पठामः शिक्षकस्य पाठनात् पूर्वम् अनेन विषयस्य समाधानं भवति। परे पठनम् इत्युक्ते शिक्षकस्य पाठनात् परं यदि वयं तमेव विषयं पठामः तेन अस्माकं किं भवति ज्ञानं दृढीकरणं भवति पुनश्च नूतनं किमपि ज्ञातुं पारयामः पुनश्च बहिः संसारेण साकमपि अस्माकं सम्पर्कं स्थापयितुमपि शक्नुमः। तत् सम्यक् विकल्पः अत्र चतुर्थः अस्ति एव। परवर्ती प्रश्नः अस्ति प्रश्नपत्राणाम् उद्देश्यं वर्तते। प्रश्नपत्रं वयं किमर्थं निर्माणं कुर्मः अस्माकम् उद्देश्यं किम् अस्ति अभिव्यक्ति ग्रहणं सर्वे विकल्पाः संस्कृतिज्ञानं। पश्यामः चेत् प्रश्नपत्राणाम् उद्देश्यम् अस्माकं भवति छात्राः स्वस्य अभिव्यक्तिं परिप्रकाशयन्तु तद् एकम् अस्माकं लक्ष्यम् अस्ति। परवर्ती समये अस्ति ग्रहणं ते विषयान् अपि ग्रहणं कुर्वन्तु संस्कृतिविषये अपि ते अवगच्छन्तु अतः सम्यक् विकल्पः अत्र अस्ति सर्वे विकल्पाः इति। इमे सर्वे विकल्पाः एव शुद्धं भवति एव छात्राणाम् अभिव्यक्तिविषये ज्ञातुं शक्नुमः छात्राः कियत् गृहीतवन्तः तदपि ज्ञातुं शक्नुमः संस्कृतिविषये अपि ज्ञातुं शक्नुमः अतः सम्यक् विकल्पः सर्वे विकल्पाः इति। परवर्ती प्रश्नं प्रति गच्छामः। ज्ञानवादी सिद्धान्तानुसारं बालः अधिगमनं प्रभाविरूपेण कुर्वन् यदा कक्षा शिक्षकस्य नियन्त्रणे स्यात् तथा च सः छात्राणां कृते अधिकम् अवकाशं न ददाति अथवा व्याकरणस्य नियमान् कण्ठस्थीकर्तुं छात्रान् प्रोत्साहयति कृष्णफलकात् छात्राः स्पष्टतया उत्तराणि लिखन्ति कौशल आधारितकार्येषु गतिविधिषु च सहभागं ग्रहीतुं शिक्षकः छात्रान् प्रोत्साहयति। अतः यदि पश्यामः चेत् तत्र समीचीनविकल्पः भवति चतुर्थविकल्पः एव। किम् अस्ति पश्यन्तु एकवारं विकल्पम् अवगच्छन्तु एव। विभिन्नकौशले ज्ञानवादी सिद्धान्तः इत्युक्ते ज्ञानस्य अधिगमनम् इत्युक्ते ज्ञानवादी सिद्धान्तानाम् अनुसारं बालः अधिगमनं प्रभावरूपेण कुत्र स्थापयति सम्यक् रूपेण छात्राणां ज्ञानस्य प्रभावः कुत्र भवति इति प्रश्नं करोति सामान्यरूपेण। इत्युक्ते छात्रः यद् अधीतवान् तद् ज्ञानं स्थायीरूपेण कुत्र भवति यदि कक्षाशिक्षकस्य नियन्त्रणं भवति तेन छात्राणां ज्ञानस्य विकासः भवितुमर्हति वा कदापि न। कक्षा यदि शिक्षकस्य नियन्त्रणे भवति तेन छात्राणां कदापि ज्ञानस्य विकासं भवितुं नार्हति। व्याकरणस्य नियमानां कण्ठस्थीकरणति अनेन छात्राणां ज्ञानस्य वर्धनं भवितुमर्हति वा न। कण्ठस्थीकरणद्वारा कदापि ज्ञानस्य वर्धनं न भवति। कृष्णफलकात् स्पष्टतया उत्तराणि लिखन्ति तेनापि कदापि भवितुं नार्हति। केन भवितुमर्हति विभिन्नकौशलित आधारितकार्येषु गतिविधिषु सहभागं करोति यदि छात्रः तेन किं भवति छात्रस्य ज्ञानस्य विकासः भवति। अतः समुचितविकल्पः चतुर्थविकल्पः भवति। परवर्ती प्रश्नः अस्ति मौखिकपरीक्षायाः भेदः वर्तते
निबन्धपरीक्षा, वस्तुनिष्ठपरीक्षा, शलाकपरीक्षा, अन्वयलेखनम् इति पश्यामः चेत् मौखिकपरीक्षा भेदः अस्ति। निबन्धात्मकपरीक्षा, वस्तुनिष्ठपरीक्षा, शलाकपरीक्षा, अन्वयलेखनम्। अत्र सम्यक् विकल्पः भवति अन्वयलेखनम् इति। अन्वयलेखनं भवति क्षम्यतां शलाकपरीक्षा, मौखिकपरीक्षा भेदः अस्ति भवति शलाकपरीक्षा। अन्ये निबन्धात्मकलेखः लेखनात्मक अस्ति, वस्तुनिष्ठपरीक्षा लेखनात्मक अस्ति, अन्वयलेखनमपि लेखनात्मक अस्ति एव। सम्यक् विकल्पः अत्र शलाकपरीक्षा एव भवति। उत्तमश्रोता कः भवति? कथं शब्दस्य कथनं भवति इति ज्ञातुं शक्नोति, कथं भावनायाः उपयोगः भवति इति अभिज्ञातुं शक्नोति, अथवा पृष्ठस्य प्रश्नस्य उचितं प्रतिक्रियां दातुं शक्नोति, अथवा प्रत्येकं शब्दस्य समुचित उच्चारणं कर्तुं शक्नोति। उत्तमश्रोता कः अस्ति इति प्रश्नं करोति। प्रश्नः भवति उत्तमश्रोता शब्दस्य कथनं भवति इति ज्ञातुं शक्नोति, तत्तु सर्वे कर्तुम् अर्हन्ति, अतः अयं विकल्पः न भवति। कथं भावनायाः उपयोगः भवति इति अभिज्ञातुं शक्नोति, एतदपि सामान्यं भवति एव। तृतीयविकल्पं पश्यन्तु, पृष्ठस्य प्रश्नस्य उचितां प्रतिक्रियां दातुं शक्नोति। यदा कश्चन प्रश्नं करोति तस्मिन् समये तस्य प्रश्नस्य यदि सम्यक् रूपेण सः यदि उत्तरं दातुं शक्नोति, प्रश्नस्य उचितां प्रतिक्रियां दातुं शक्नोति, सः उत्तमश्रोता अस्ति इति वक्तुं शक्नुमः। प्रत्येकशब्दस्य समुचित उच्चारणं कर्तुं शक्नोति, सः तु कदाचित् भाषणकार इति वक्तुं शक्नुमः। उत्तमश्रोता कः अस्ति? प्रत्येकप्रश्नस्य उचितां प्रतिक्रियां, यदा यः यदृशं प्रश्नं पृच्छेत् तस्मिन् समये यदि सम्यक् रूपेण यदि प्रतिक्रियां दर्शयति, तेन सः उत्तमश्रोता इति वक्तुं शक्नुमः एव। लेखनशैल्या परीक्षणं कै प्रश्ने भवति? लेखनकौशलानां परीक्षणं कीदृशाः प्रश्नाः भवन्ति? वस्तुनिष्ठप्रश्नः, सत्यासत्यप्रश्नः, मेलाप प्रश्नै, निबन्धात्मकप्रश्नै। लेखनकौशलस्य विकासनिमित्तं यदि वयं पश्यामः, तदर्थं समुचितविकल्पः भवति एव निबन्धात्मकप्रश्नः इति। निबन्धात्मकप्रश्ने वयं नाम छात्राणां परीक्षणं कर्तुं शक्नुमः एव, छात्रस्य कियत् लेखनकौशलस्य विकासः अभवत् इति। मित्राणि, भवन्तः कियत् अङ्कान् प्राप्तवान् कामेण्ट् बाक्स् मध्ये निश्चयेन वदन्तु। मित्राणि, मिलामः आगामिसत्रे, तावत्पर्यन्तं विरमामि। जयतु भारतं, वन्दे संस्कृतं, वन्दे मातरं। धन्यवादः मित्राणि। यदि कक्षासम्बन्धी कापि समस्या अस्ति चेत् कामेण्ट् बाक्स् मध्ये निश्चयेन वदन्तु। शुभरात्रि, मिलामः अग्रे।